इष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चिच्छलमपि जातु तिष्ठत्य कर्मकृत् कार्यते शवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्त्विन्द्रियाणि मनसा नियम्य रभते अर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणः शरीरयात्रापि छते प्रसिद्धेन कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञाः प्रजात् सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एष वोऽस्त्विष्टकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परं यथा इष्टान् भोगान् हि यो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तान् प्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः मुञ्जते ते त्वघं पापाः ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यः यज्ञः कर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सत्त्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रियारामः मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थः न कृतेनेह कश्चन न च सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर सक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्म ब्रह्मोद्भवं विद् कर्मणैव संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तरन् वर्तते न मे पार्थास्ति कर्तव्यं त्रिलोकेषु किञ्चन नानमाप्तवमाप्तव्यं वर्त एव च कर्मणि यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः मम वर्त्मानो वर्तन्ते मनुष्याः पार्थ सर्वशः श्रीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि मा प्रजाः सक्तः कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्यात् विद्वांस तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहं बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां योषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतिर्क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीत् निर्ममो भूत्वा नित्यसुखतज्वरः एमे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः उच्यन्ते तेऽपि कर्मभिः एत्वे तदभ्य सूयन्तः
प्राणतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टानचेतसः सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषव्यवस्थितौ तयोर्नशमागच्छेत् तोह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मविघ्नः प्रधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः प्रधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनुच्छन्नपि वार्ष्णेय बलादिवनियोजितः श्रीभगवानुवाच काम एष क्रोध एषः रजोगुणसमुद्भवः शनु महापाप्मा विद्येनमहमेजिनं धूमेनाव्रियते वह्निः यथा धर्षोन्मलेन च तोल्भेनावृतो गर्भः तथा आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण नलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्मोहयत्येषः ज्ञानमावृत्य देहिनं तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पापानं प्रदह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना यः शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्थोऽध्यायः ज्ञानयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तमिमं राजर्षयो विदुः सकाले नेह महता योगो नष्टपरन्तप स एवायं मया तेत्य युक्तः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं एतदुत्तमम्। श्रीभगवान् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयात् प्रमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप अजोऽपि सन्नव्ययात्मा भूतात्मा ईश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवामि आत्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतं धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषी लोके सिद्धिर्भवतु कर्म च चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययं न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽपि जानाति कर्मभिर्न सपद्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः
पुरकर्मैव तस्मात्कं पूर्वैः कृपं किं कर्मेति तव योत्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं कर्मणो गतिः द्रव्ये कर्मण्य कर्म पश्येत कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जितः ज्ञानानिदग्धकर्माणं तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तनिराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा त्यक्त्वा सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन् नाप्नोति किल्बिषं यदृच्छया लाभसन्तुष्टः द्वन्द्वातीतो विमत्स्वरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य नानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविधीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्मत्नो ब्रह्मणामुदं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनां दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं नैवोपजुह्वति श्रोत्रादीनेन्द्रियाण्ये इन्द्रियाग्निषजुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषजुह्वति सर्वाणीन्द्रियकर्माणि ज्ञानसर्वाणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञस्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः अपाने जुह्वति प्राणं प्राणे प्राणं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणां प्राणेषु जुह्वति सर्वेऽपि एते यज्ञविदः यज्ञक्षपितकल्मषाः अपाने जुह्वति यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनं नायं लोकोऽस्ति न परः न सुखं संशयामि नायं लोकोऽस्ति यज्ञस्य कुतोऽन्यः कुरु सप्तमम् एवं बहुविध यज्ञाः एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे कर्मजं विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद् यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन विप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानम् ज्ञानेन यतेन्द्रिये यज्ञत्वा न पुनर्मोहम् एवं न्यास्यसि पाण्डव येन भूतन्यशेषेण अपि चेतसि पापेभ्यः भोजनं सर्वेभ्यः पापकृत्समः सर्वं ज्ञानप्रमेणैव वृजिनं सन्तरिष्यसि यतैतान्ति समित्तोऽग्निः भस्मसात् कुरुते ज्ञानानि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन पवित्रमिह विद्यते तत् कालेनात्मनि विन्दति दावान् लभते ज्ञानं परां शान्तिः न चिरेण अज्ञश्च श्रद्धानश्च
परः असकं संशयात्मः यतैतां योग लोकसं योग योगसं योग संन्यस्त योगसन्न्यस्त कर्माणं कर्माणं ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि निबद्ध निबध्नन्ति धनञ्जय तस्माद् तस्मादज्ञानसम्भूतं हृष्टं ज्ञानासीनात्मनः चित्त्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः। ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणं कृष्ण पुनर्योगं च संशसि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगौ पृथग्भागाः प्रवदन्ति न पण्डिताः एकमप्यस्थितः सम्यक् उभयोर्विन्दते फलं। यत्साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्यत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् स्वशन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्यधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण फले शक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यस्य स्थे सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं। तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः। विद्याविनयसम्पन्ने ब्रह्मणे गविहस्तिनि सुनिचैव स्वपाके च पण्डिताः समदर्शिनः। इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थितः। न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं। स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः। बाह्यस्पर्शेष्वसक्तात्मा विन्दन्त्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते। ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधाः। शक्नोति हैव यशोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः। योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति। लभन्ते ब्रह्मनिर्वाणं रक्षयः क्षीणकल्मषः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः। कामक्रोधा
कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शन् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम अनुवाच अथ षष्ठोऽध्यायः फलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगरूढस्य तस्यैव शमः कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनादितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुहृन्मित्रार्युदासीना मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयतचित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं चैराज्जिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयन्नचलस्थिरम् सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभीः ब्रह्मचारिव्रते स्थितः मनः संयम्य युक्त आसीत् मत्परः युञ्जन्नेवं तदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्स्यं स्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चान्तिस्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यथा दीपो निवातस्थः
गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यानात्मनि तुष्यति सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियम् वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचार्यते तं विद्या वियोगं योगसंज्ञितं स निश्चयेन योक्तव्यः योगो निर्विण्णचेतसा संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येवावशन्नयेत् प्रशान्तमनसं ह्येनं योगिनं सममुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्ष्यते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतत्साहनश्यामि सचलत्वा कृष्ण परं प्रमाथि बलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करन् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मना योगः दुष्प्राप इति मे मतिः वश्यात्मना श्रद्धयोपेतः योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमिता नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि
एतान् एता- एतान् एतन्निश्चयं कृष्णः यत्तुमर्हस्य शेषतः त्वदस्य त्वदन् त्वदन्यसंशदस्य त्वदन्यसंशयस्यात् विनाशस्तस्य विद्यते न हि कल्याणकृत् कृत् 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 कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतं लोकान् उषित् शुचीनां श्रीमतां ये योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् संयोगं लभते पौर्वदेहिकम् यतते च ततो भूयः संसिद्धौ कुरुनन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगौ शद्भाद् ब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धवान् भजते यो समे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे सप्तमोऽध्यायः ज्ञानविज्ञानयोगः श्रीभगवानुवाच मय्या सप्तमनाः पार्थ योगं यञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्यामि शेषतः यत् ज्ञात्वा नेह भूयो न च ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये एतदावपि सिद्धानां कश्चित् मां वेत्ति तत्त्वतः भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टदा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम् जीवभूता महाबाहो एदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणि इत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिकणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः के परुषं ऋषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसो जीवनं सर्वभूते
भूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावाः राजसास्तामसाश्रये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययं दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः मायया बहुतज्ञानाः आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं च मम प्रियः उदाराः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्ति तत्सह युक्तात्मा मामेवानुत्तमां गतिम् स्वामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्ते न देवताः तं तं नियममासाय प्रकृत्या नियता स्वया यो यो याम्यां तनुं भक्तः श्रद्धार्थितुमिच्छति तस्य तस्याचरां श्रद्धां तामेव विददाम्यहं सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवेजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तः मम भूतमहेश्वरम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत द्वेषसमुत्थेन द्वन्द्वमोहेन भारत सुख सर्वभूतानि कौन्ते सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। ओम श्री कृष्णाय परमात्मने नमः। अथ अष्टमोऽध्यायः अक्षरपरब्रह्म योगः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं भोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं गोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं न्यूयोऽस्मि यतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरः निसर्गः कर्मसंज्ञकः अधिभूतं भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन्मुक्त्वा कलेवरं यः प्रयाति च मद्भावं याति नास्त्यत्र संशयः यं यं वाचि स्मरन् भावं यदत्यन्ते कलेवरं तं तमेव इति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्यत मय्यर्पितमनो बुद्धिः मामेवैश्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिनः परमं पुरुषं दिव्यं याति पार्थान् चिन्तयन् कविं पुराणमनुशासितारम् अनोरणीयां समनुस्मरेभ्यः सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक्
सतं परं पुरुषमुपैति दिव्यं यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि च मूर्ध्याधायात्मनः प्राणम् आस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन्मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतम् अनन्यचेता सत्त्वं यो मां स्मरति नित्यशः तस्याहं जगवः नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म यत्खालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः हा ब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य कौन्तेय पुनर्जन्म न विद्यते सहस्रैकपर्यन्तम् अहर्यब्रह्मणो विदुः रात्रिमिव शस्त्रान्तं देहोरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसम्यके भूतग्रामस एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वसः पार्थ प्रभवत्यहरागमे परस्तस्मात् भावोऽन्यः अव्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्य परः पार्थ भक्त्या लभ्यस्त्वमन्यया यस्यान्तःस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्तिकं कालं वक्ष्यामि भरतर्षभा अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायण तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गतिः हेतु जगतः शाश्वते मते एतया याति नावृत्तम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगितो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रविष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानोपैति साध्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरपरब्रह्मयोगो नाम अष्टमोऽध्यायः। अथ नवमोऽध्यायः राजविद्या राजगुह्ययोगः श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्यामि न सूयवे ज्ञानं विज्ञानसहितं विज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं कर्तुमव्ययम् अश्रद्धदानां पुरुषाः धर्मस्यास्य परन्तपा अप्राप्य मां निवर्तन्ते संसाररत्मनि मया ततमिदं सर्वं जगतव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेषु अस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थः ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुस्सर्वत्र भौमः तथा सर्वाणि भूतानि मत्स्थानीति वदारय सर्वभूतानि कौन्तेय प्रतिगृह्णाति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विशिष्याम्यहं सर्वपुंसामस्तभ्यादिश्यामि पुनः पुनः भूतग्रामं कृष्णम् अवशम्भवितेर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जया उदासीनवदासीनं तेषु कर्मसु मया चिक्षेण कृतेषु चराचरं चेतनानेन कौन्तेय यदि परिवर्तते अवजानन्ति मां मूढाः मानुषीं धर्माश्रितं परं भावजानन्तः मम भूतमहेश्वरं मोघाशामोघकर्माणः मोघज्ञानविचेतसः राक्षसीमासुरीं चैव भीममीशिताः महात्मानस्तु मां पार्थादयीमाश्रिताः मुदन्ति रम्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं गीतयन्तो मां विदन्तश्च दृढव्रताः अनुष्ठयन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः सदाहमहमौषधं मन्त्रोऽहमहमेवार्जुनः गिरहं पितामहस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः सामयतिरेव च गतिर्भक्ता प्रभुसाक्षी निवासशरणं स्मृत
सर्वप्रयस्तानं निदानं बीजमव्ययं तपाम्यहमं वर्षं गृह्णामि सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमपापूतपापाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् एतं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मच्चलोकं विशन्ति एवं त्रयी धर्मोऽनुप्रपन्नाः गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां वेदना परिपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वे ज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनादश्चवन्ति ते यान्ति देवव्रता देवान् पुण्यान्ति विदुव्रताः भूतानि यान्ति भूतेज्याः यान्ति मद्याजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तिप्रहृतम् अश्नामि प्रयतात्मनः यत्करोषि तस्मात् घोषि ददास्यत् यत् तपस्यसि कौन्तेय तत्पुष्पमदर्पणं शुभाशुभफलैरेव मुक्ते कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा युक्तो मां उपैष्यति समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयिते तेषु चाप्यहम् अपि चेत् दुराचारः भजते मामनन्यभाक् साधुरेव समं तव्यः सम्यग् दृष्टो हृदः क्षिप्रं भवति धर्मात्मा शान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः नश्यति मां पार्थव्यपाश्रित्य ये पापयोनयः स्त्रियो वैश्याः तथा शूद्राः तेऽपि याति परां गतिम् किं पुनर्ब्राह्मणाः पुण्याः भक्ता राजश्रेष्ठदा नित्यं सुखं लोकमिमं प्राप्य वदस्व मां मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैशिष्टि स्वयम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजयोगो नाम नवमोऽध्यायः। अथ दशमोऽध्यायः विभूतियोगः श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यय न मे विदुःसर्वणाः प्रभवन्न महर्षयः अहमादिर्देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमशमः सुखं दुःखं भवो भावः परं चाभयमेव च अहिंसा समता तुष्टिः तपोदानं विशोषः भवन्ति भावा भूतानां मत्त एव पृथक्कृताः महर्षयः सप्त पूर्वे चत्वारो वनवस्तथा मद्भावा मानसा जाताः येषां लोकैमा प्रजाः एतां विभूतिं योगं च ममयो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन मुच्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां तथा भावसमन्विताः मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं तां विभूतियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानदं तमः नाशयाम्यात्मभावस्तः ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वां च सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव प्रविश मे सर्वमेतद्भुतं मन्ये तन्मां वस्तु केशव नैते भगवन् व्यक्तिं चतुर्देवान् दानवाः स्वयमेवात्मनात्मानं प्रेतत्वं पुरुषोत्तमं भूतभावनभूतेश देवदेव च गप्पते भक्तमरसशेषेण दिव्यायात्मभूतयः यापि विभूतिभिर्लोकान् मां त्वं यापि तिष्ठसि कथं विद्यामहं योगिन् त्वां तथा प्रचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिरिः शृण्वतो नास्ति मे मृतं श्रीभगवानुवाच हं तदेव कथयिष्यामि दिव्यायात्मभूतयः प्राधान्यतः कुरु श्रेष्ठा नास्तं तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि
क्षत्राणां वंशसि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि विद्येषु चक्षुषां वसूनां पावकश्चास्मि तेजस्विनामहं पुरोधसां च मुख्यं मां उत्थिपात बृहस्पतिं सेनानीनां मम स्कन्दः सरसामस्मि सागरः मत्तेकं रुद्रं विरामस्म्यक्षरं विज्ञानां तथैग्नोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैः तिमाममुतोभवम् ऐरावतं कलेन्द्राणां नराणां च नरातिभम् आयुधानामहं वज्रं धेनूनामस्मि कामुकः प्रश्नशात्मकं दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां परिणोयारसामहं पितॄणामर्यमा चास्मि नमस्येमितामहं करालाक्षास्मि दैत्यानां कालकलयतां मृगाणां च मृगेन्द्रोम् वैनतेश्च पक्षिणां पवनपर्वतामस्मि रामशस्त्रभृतामहं प्रधानामकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादरं तश्च भक्तं जैवाहमक्षराम् आध्यात्मविद्याविद्यानां वादप्रवृत्तामहम् अक्षराणामकारोऽस्मि मन्दोसामस्श्च अहमेवाक्षरकालः ताताहं विशतोमुखः मृत्युसर्वहरश्चाहम् उपवश भविष्यतां कीर्तिश्रीर्वाक्नारीणां स्मृतिर्मेधा च दीक्षमाम् साम्नां गायत्री च सामहं मासानां मर्गशीर्षोऽहं ऋतूनां समाग्रः द्यूतं चलेतामस्मि तेजस्विनामहं व्यवसायोऽस्मि सत्यं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनां वचनाकविः दण्डोदमयतामस्मि मित्रस्मि स्पृशदां पवनं चैवास्मि मुख्यानां ज्ञानज्ञानवताम् सर्वभूतानां बीजन्तमर्चना तस्य विज्ञाप्तं सदाचरं नाम तोऽस्ति मम दिव्यानां भूतीनां परं तपा चतुर्थे भूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमन्तोक्षितमेव वा तत्तदेव तत्सत्त्वं मम तेजं सम्भवम् अथवा बहुनैतेन किन्नातेन तवाचना तिष्ठत्याहमिदं कृष्णमेकांशेन स्थितो जगत् ॐ तस्य श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। ॐ श्री परमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूपसन्दर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष महात्म्यमपि चाव्ययम् एवमेतद्यथार्थत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वरं ततो मे त्वं दर्शयामात्ममव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसूरुद्रान् अश्विनो मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्यश्चर्याणि भारत इहैकस्थं जगत्कृत्स्नं पश्याद्यः सचराचरं मम देहे गुडाकेश यच्छान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्य देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टः पृष्ठरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्त्वदेव देहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्मानमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान्
अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वा सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तानलार्कद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तं ध्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयेकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमिदं तवोग्रं लोकत्रयं प्रव्यथितं महात्मन् अमीहित्वा स्वरसङ्घा विशन्ति केचित् विलग्ना प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्यान् वसवो ये च साध्याः विश्वेश्विनो मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहुदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकाः प्रव्यथितास्तथाहम् नभस्पृशं दीप्तमनेकवर्णं व्याताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णु द्रष्टाकरालानि च ते मुखानि दृष्ट्वैव कालाननसन्निभानि दिशो न जाने नाभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां धतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्घैः भीष्मो द्रोणसूतपुत्रस्तथासौ सहास्मदीयैरपि मोदमुख्यैः वक्राणि ते मराणा विशन्ति दष्टाकरालानि भयानकानि केचित् विलग्ना दशनान्तः नरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहुवोऽम्बुवेगाः समृद्धमेवाभिमुखा द्रवन्ति यथा तवामि नरलोकवीराः विशन्ति वक्त्राणि विज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्राणि समृद्धवेगाः लेलिह्यसेग्रसमानः समन्तात् लोकान् समग्रान् वदने ज्वलब्धिः तेजोभिरापूर्य जगत्समग्रं भास्तस्य प्रतपन्ति विष्णु आख्याहि मे को भवानुग्ररूपः नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धः लोकान् समाहर्तुमिह प्रवृत्तः ऋते पीत्वा न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनिकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रुं भुङ्क्ष राज्यं समृद्धं मयेवेते निहताः पूर्वमेव निमित्तमात्रं भव सन्न्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतां स्वं जयिमा व्यतिष्ठाः युध्यस्व जेतासि रणे सपत्नान् सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतः प्रणम्य सञ्जय अर्जुन उवाच स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्तेन न मेरन्महात्मन् गरीह्यसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्ते सुसहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तम् हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं
मया प्रमादात् प्रणयेन वापि यच्छापहर्षादमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽथवाप्युच्युत तत्समक्षं तक्षामये त्वामहमिप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूजश्च गुरुगरीयान् न त्वत्समोऽस्त्यभ्यधिकः कुतोऽन्यः लोकत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीढ्यं पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियारारसि देवसोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनेव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तु अर्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न द्रष्टपूर्वम् न वेदयज्ञाद्यनेन दानैः न च क्रियाभिर्न ततोभिरुग्रैः एवं रूपशक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर माथे व्यथा मा च विमूढभावः दृष्ट्वा रूपं घोरमीड्रुं ममेदं व्यपेतभिः प्रीतमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेज्यया शक्यम् एवं विदो द्रष्टुं दृष्टवानसि माम्यता भक्त्या त्वनन्यया शक्यः अहमेव विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमः मद्भक्तसङ्गवर्जितः निर्वैरसर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपसन्दर्शनयोगो नाम एकादशोऽध्यायः। श्री परमात्मने नमः। अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ताये भक्ताः स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे तमामताः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् तन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहाद्भिरवाप्यते एतु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धृता संसारसागरे भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मनाः धत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अथ ऊर्ध्वन्न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमाप्स्यसि अथैतदप्यसक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यथात्मवान्
श्रेयो हि ज्ञानमभ्यासात् ज्ञानाज्ञानं विशिष्यते ज्ञानात् कर्मफलत्यागः त्यागाश्चान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धेयो मद्भक्तः मे प्रियः यो न हृष्यति न यस्मान्नो जुयते लोकः लोकान्नो जुयते च यः हर्षामर्षभयोद्वेगैः मुक्तो यस्य च मे प्रियः अनपेक्षश्रुतिर्दक्षः उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् यस्य मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जिताः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः ऋतुधाम्नामृतमिदं प्रोक्तं पर्युपासते श्रद्दधानामत्परमाः भक्तास्तेतीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। ओम श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञविभागयोगः। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चकेन्द्रियगोचराः इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्गः पुत्रदारविवादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरञ्चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णुप्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विध्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे
हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरं त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूतपृथक्भावम् एकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। ॐ श्रीकृष्णाय परमात्मने नमः। अथ चतुर्दशोऽध्यायः गुणत्रयविभागयोगः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहं बीजप्रदः पिता सत्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनं प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे सञ्जयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमुच्यत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजः सत्त्वं तपश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारस्मिन् प्रकाश उपजायते ज्ञानं यथा तदा विद्यात् विशुद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन
यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः कृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च रजसो लोभ एव च प्रमादमोहो तमसः भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्थाः मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्थाः अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रिं देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तोऽमृतमश्नुते अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो किमाचारः कथं चेत् त्रीन् गुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि अनिवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचार्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टास्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते माञ्चयो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। ओम श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अध पंचदशोऽध्यायः पुरुषोत्तम प्राप्ति योगः। श्री भगवानुवाच ऊर्ध्वमूलमदः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसुतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चातिर्न च सम्प्रदिष्टा अश्वत्थमेनं सुविरूढमूलम् अन्ने కనపడుతుందండి. అనురాధ గారు చదవండి. కంటిన్యూ అవ్వండి. సుధా కోఆర్డినేట్ చేయండి. అనురాధ గారు చదవండి, వినిపిస్తోంది మనకి. నరూపమస్యేహ తథోపలభ్యతే నాంతో న చాతిర్న చ సంప్రతిష్ఠా అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తి ప్రసుతా పురాణి నిర్మాణమోహాజితసంగదోషాः అధ్యాత్మనిత్యా వినివృత్తకామాः ద్వంద్వైర్విముక్తా సుఖదుఃఖసంజ్ఞైः గచ్చన్త్యమూఢాः పదమవ్యయం తత్ न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम मय्वांसो जीवलोके जीवभूतः सनातनः मनःषष्ठाण्येन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं च चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनुश्चायं विषयानुपसेवते उत्क्राममन्तस्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति
पश्यन्ति ज्ञानचक्षुषः यतं तो योगिनश्चैनं पश्यन्त्यात्मन व्यवस्थितं यतं तो व्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं तच्चन्द्रमसि यच्छाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरक्षाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमं पुरुषस्त्वन्यः परमात्मेतुदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्य ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्मूढः जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम प्राप्तियोगो नाम पंचदशोऽध्यायः। जय गुरुदत्त। ओम श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः। श्रीभगवानुवाच अवयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्चैन्द्रश्च स्वाध्याय तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनं दयाभूत् स्वलोलुप्त्वं माधवम् ईरचापलं तेजः क्षमा शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवी हरिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं जाभिजातस्य पार्थसम्पदमासुरी दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता माहि च सम्पदं दैवीम् अभिजातोऽसि पाण्डव स्वभूतशर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विष्णुशप्सुक्तः आसुरं पाठमेशनु प्रवृत्तिं च निवृत्तिं च जनाना विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते यद्राहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दुष्टिमवष्टभ्य नष्टात्मानोर्वबुद्धयः प्रभवन् शुक्रकर्माणः शयान् जगतोस्ताः काममाश्चर्यनवनानमदान्विताः मोहादुषित्वा सद्ग्राः वर्धन्ते शुचिव्रताः चिन्तामप्रमेयां च प्रलयन्तामुपाश्रिताः कामोपभोगपद्मः एतावत् निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईशन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयात् इदमद्य मया लब्धमिमं प्राप्स्ये मनोरथम्
इदमस्तीतमपि मे भविष्यति पुनर्जन्म असौ मया कश्यतुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आर्योऽभिजनवानिस्मि कोऽन्योष्टिष्यति सोमय यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानि विमोहिताः अनेकचित्तविभ्रान्तः मोहाजालसमावृताः निःशक्तकामभोगेषु पतन्ति नैनिकेषु च आत्मसम्भावितास्तब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनावित्पूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संस्कृताः मामात्मपरदेहेषु प्रद्विषन्तव्यसूयकाः तानहं विस्तक्नुरन् संसारेषु नराणां क्षिपान् विद्वस्तमसु बनासु दिवेव योनिषु आशुदीम्योनिमापन्नाः मूढा जन्मनि जन्मनि मामुग्धाप्येव कौन्तेय ततो याति पदां ततो यान्ति तमां गतिं विविधं नरकसेद्यं द्वारं नाशनमात्मनः कामं क्रोधस्तथा लोभः तस्मै तत्तजं त्यजे एतैर् विमुक्तः कौन्तेय तमोद्वारैस्ति भिन्नः आचर्यत्यात्मनश्रेयः ततो याति पदां गतिम् यस्यास्त्रविधिमुत्सृज्य वर्तते कामकार्थानस्य सिद्धिमवाप्नोति निष्कं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कायाकार्यव्यवस्थितौ यात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहारसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। ॐ श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः श्रद्धात्रयविभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्णा सत्त्वमाहोरजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावज सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धास्थिरारुद्याः आहारा सात्विकप्रियाः कट्वं ललवणा तृष्णा तीक्ष्णरूक्षविदाहिनः आहारा राजसश्रेष्ठाः दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं चेत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। अफलाकाङ्क्षिभिर्यज्ञः विधिदुष्टो य युज्यते द्रष्टव्यमेवेति मनः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तैर्यज्ञं विद्धि राजसं। विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्राज्ञा पूजनं शौचमार्दवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं चेत् स्वाध्यायाभीषणं चैव वाङ्मयं तप उच्यते। मनःप्रसादः सौम्यत्वं मौनमात्रविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिहा प्रोक्तं राजसञ्चलं मध्रुवं मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योच्छादनार्थं वा तत्तामसमुदाहृतं दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं
सात्विकं स्थितं यत्तु प्रत्युपकारार्थं खलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं सात्विक राजसंस्कृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असकृतमवज्ञातं तत्तामसमुदाहृतम्। ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपक्रिया प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिना तदित्यनभिसन्धाय फलं यज्ञतपक्रिया दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत्र युज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिः सदितिरोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं चेत् असदित्युज्यते पार्थ न च तत्रेत्यनो ह्यः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। జై గురుదత్త సార్. నేను ప్రఖ్యాతి వాళ్ళ మా అమ్మగారినండి. ప్రఖ్యాతికి బాగాలేదు, ప్రకృతి కంటిన్యూ చేస్తుందండి 18th చాప్టర్. చదవమనండి. अष्टादशोऽध्यायः मोक्षसंन्यासयोगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिसूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कयो विदुः सर्वकर्म फलत्यागं प्राहुस्त्यागं विचक्षणाः त्याज्यं दोषोदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्माणि त्याज्यं चापरे निश्चयं शृणु मे तत्र त्यागे परच सत्तमा त्यागो विपक्ष व्याघ्रचित्तसम्भगीतः यज्ञदानतपः कर्माणि त्याज्यं कार्यमेव तत् यज्ञदानतश्चैव पावनानि मनीषिणां एतानि कर्माणि सर्वं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् एतस्य संन्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येतत् कर्म कायक्लेशपयाति चेत् सत्त्वाराजसंत्यागं नैव त्यागफलं लभेत् कार्यमित्येतत् कर्म नियतं क्रियते ऋणासङ्गं त्यक्त्वा फलं चैव सत्यागः साधिकोमतः तद्वेष्य कुशलं कर्म कुशलेनानुसद्यते त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः नहि देहभृता शक्तिं त्यक्तुं कर्माणि शेषतः यस्तु कर्म प्रत्यागी सत्यागी च विधीयते अनिष्टमिष्टमिश्रं च त्रिविधं कर्मणः फलं भवेत्यत्यागिनां प्रीत्या न संन्यासिनां क्वचित् पञ्चैतान् महाबाहो कारणानि बोधने साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तदा कर्ता करणं च पृथग्विधविधाश्चेष्टा दैवं चैवात्र पञ्चमं शरीरवाङ्मनो विर्यत कर्म प्रारब्धेनः न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तया पश्यति कृतबुद्धिता न पश्यति दुर्मतिः येस्य नाहं कृतो भावः बुद्धिर्यस्य लिप्यते हत्वापि सैमान् लोकान् नरन्ति न विद्यते ज्ञानं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिविधैव गुण वेदतः प्रोचिते गुणसंख्याने यदा वश्रुन्तान्यपि सर्वभूतेषु येनैकं भावमवेमि ते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन ते ज्ञानं नानाभावान् विदान् वेति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यत् कृष्णवदेकस्मिन् कार्ये सप्तमहेतुकम् अतत्वादवल्पञ्च तत्तामसमुदाहृतं नियतं संगरहितम् अरागदृष्टः कृतम् अपलप्रेचना कर्म यत्तत्सात्विकमुच्यते यत्तु कामेषु न कर्म साहंकारेण अपनः क्रियते बहुलायासं तत्राजसमुदाहृतम् अनुबन्धं च हिंसा नपेक्षितं पौरुषं मोहादारिप्ते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गोनं वादि तृप्तिसम्मितः सिद्धिसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते प्रागिकर्मफलप्रियसु लुप्तो हिंसात्मको च यशोकान्वितः कर्ता राजसः परिकीर्तितः युक्तः प्रकृतिस्तब्धः षटोनशक्तिकोलसः दीर्घसूची च कर्ता तामसोच्यते बुद्धेर्भेदनृत्यश्चैव गुणतस्त्रिदं शृणु रोचमानाशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्यकार्ये भयाभे एवं तं मोक्षं च वेत्ति बुद्धिस्सापादसात्विकी या धर्मं च कार्यं च कार्यमेव च धावत् प्रजानाति बुद्धिस्सापाद राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतां च बुद्धिस्सापाद तामसी तृतीया या धारयते मनःप्राणेन्द्रियक्रियाः योगेन व्यभिचारिण्या बुद्धिस्सापाद सात्विकी क्या धर्मकामार्थान् व्याधारयते प्रसंगेन फलाकाङ्क्षी धृतिस्सापाद राजसी तया स्वप्नं भयं शोकं विषादं मदमेव च तयो मुञ्चति दुर्मेधः धृतिस्सातां सीमतां सुखं द्विदानीं प्रीतं शृणुये भरतर्षभा अभ्यासाद्रमतेऽत्र दुःखान्तच्च निगच्छति एतदग्रे विषयमेव परिणामे मुक्तोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादशं विषयेन्द्रियसंयोगात् एतदग्रे मुक्तोपमं परिणामे विषयमेव तत्सुखं राजसंस्थम्
यदग्रेचानुबन्धे च सुखं मोहन्मात्मनः निद्रालस्य प्रमादोक्तं तत्तामसं दावृतम् अतदस्य पृथिव्यां वा दिवि देवेषु आपणः सत्त्वप्रवृत्तिर्मुक्तं यद्यपि स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियविषां शूद्राणां च परं तपा कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तभिष्टुषं चाद्रात्रमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजोधृतदाक्षमिद्यशापलायनं कालमीश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषि औरक्ष्वाणिज्यं वैश्यकर्म स्वभावजं परिच्छेद्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभितः संसिद्धिं लभते नरः स्वकर्मणि तत्सिद्धिं यदा विन्दति तच्छृणु एतत् प्रवृत्तिर्भूतानां येन सर्वविदप्ततं स्वकर्मणा तपभ्यश्च सिद्धिं विनित्यमानाः श्रेयान् सुधर्मो परधर्मासु निश्चितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति कीदृशं सहजं कर्म कौन्तेय षडोषमपि नच्यते सर्वारम्भा हि दोषेण धूमेनाग्निरावृताः असक्तबुद्धिः सर्वत्र जितात्मा युक्तस्पृहः नैष्कर्म्यसिद्धिं परमां सन्न्यासेनादि गच्छति सिद्धिं प्राप्तो यदा ब्रह्म तदाप्नोति निबोध मे तमासेनैव कौन्तेय निष्ठाज्ञानस्य अपरा तृतीयत्मानं नियम्य च शब्दादीन् विषयान् सिक्त्वा रागद्वेषोऽपि तस्य च वियुक्तसेवे लघ्वर्षेतवाकाय मानसज्ञाने योगपरमो नित्यं वैराग्येन पार्षदः अहङ्कारं बलं दर्पं कामं कृतं परिग्रहं शनिर्मशान्तः ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शुश्रुत्नाकाङ्क्षति सः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मां जानाति यावान्यश्च तत्त्वतः ततो मां ततो ज्ञात्वा विश्वे तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मध्ये पाशयामत्र सादात्वाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि वैचन्यस्य मत्पराः बुद्धि उपाश्रित्य मच्चित्तस्य सम्भव मच्चित्तस्य सर्वदुर्गाणि मत्प्रसादात् तिष्ठति यत् चेतोऽहङ्कारात् निष्कृष्यति नञ्चति यदहङ्कारमाश्रित्य न विशति मन्यते व्यवसायस्ते प्रतिस्वां नियुज्यते स्वभावतेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं निश्चयेन्मम करिष्यति शोभितत् ईश्वरः सर्वभूतानां हृद्देशैर्ये तिष्ठति ब्राह्मणान् सर्वभूतानि यन्त्रारूढान् मयया तमेव शरणं गच्छात् तत्प्रसादात् तमेव शरणं गच्छात् सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्य शाश्वतं स्थिते ज्ञानमाख्यन्तं दीक्षाद्वेषतरं मया सेतदशेषेण यथेच्छसि तदा कुरु सर्वदुषितमं भूयः शृणु मे परं च इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव भक्तः मद्याजीवां नमस्कुरु मामे वैशिष्यत्यन्ते परिज्ञाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं तेन तपस्काय न भक्ताय कदाचन तदा शुश्रूषमेवाश्रम न च मामेव विस्मयति एवं परमं वीक्ष्य मद्भक्तेषु दास्यते भक्तिमयि परां कृत्वा मामेवैषि संशयः तस्मान् मनुष्येषु कश्चिन् प्रियकृत्तमः भवितानचने तस्मात् अन्यः प्रेतरो भुवि अद्यश्यते च इमं धर्म्यं संवादमावयोः ज्ञाने ज्ञानेतेनहं निष्ठास्यामि त्रिमेतिः श्रद्धावान् सूयाशा शृणुयादपि वनरः स्वमुक्तस्वभावः लोकान् प्राप्नुयात् पुण्यकर्मणात् कचिदेतच्युतं पार्थ त्वयैकाग्रीं चेतसा कचिदज्ञानसम्मोहः प्रनश्यस्य धनञ्जय अर्जुन उवाच नष्टमोहस्मृतिर्लब्धः तत्प्रसादान् मे आश्रितास्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमेव श्रौचमद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् इमं गीष्टमं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयति तस्वयं राजन् संस्मृत्या संवादमेव अद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुः तत् संस्मृत्य रूपमद्यद्भुतं हरेः विस्मयो महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयोर्भूति ध्रुवाणी तिर्मतिर्मम ओम तत्सदिति श्रीमन्महाभारते शतसहस्रिकायां संहितायां वैयासिक्यां श्रीमद्भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। अथ गीता माहात्म्यं थरोवाच भगवन् परमेशान भक्तिरव्यभिचारिणि प्रारब्धं भुज्यमानस्य कथं भवति हे प्रभो। श्रीविष्णुरुवाच प्रारब्धं भुज्यमानो हि गीताभ्यासरतः सदा समुक्तः स सुखी लोके कर्मणा नोपलिप्यते। महापापादिपापानि गीताध्यानं करोति चेत् क्वचित् स्पर्शन्न कुर्वन्ति नलिनीदलमम्बुवत्। गीतायाः पुस्तकं यत्र यत्र पाठः प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै सर्वे देवाश्च ऋषयः योगिनः पन्नगाश्च ये गोपाला गोपिका वापि नारदोद्धव पार्षदैः सहायो जायते शीघ्रं यत्र गीता प्रवर्तते। यत्र गीता विचारश्च पठनं पाठनं श्रुतं तत्राहं निश्चितं पृथ्वी निवसामि सदैव हि। गीता श्रेयेऽहं तिष्ठामि गीता मे चोत्तमं गृहं। गीता ज्ञानमुपाश्रित्य त्रीन् लोकान् पालयाम्यहम्। गीता मे परमा विद्या ब्रह्मरूपा न संशयः।
అర్థమాత్రాక్షరా నిత్య స్వానిర్వాచ్య పదాత్మిక చిదానందేన కృష్ణేన ప్రోక్తా స్వముఖతోర్జునం వేదత్రయీ పరానంద తత్వార్థ జ్ఞాన సంయుత యోష్టాదశం జపే నిత్యం నరో నిశ్చల మానసః జ్ఞాన సిద్ధిం స లభతే తతో యాతి పరం పదం పాఠే సమర్థః సంపూర్ణే తతోర్థం పాఠమాచరేత్ తదా గోదానజం పుణ్యం లభతే నాత్ర సంశయః త్రిభాగం పఠమానస్తు గంగా స్నాన ఫలం లభేత్ షడంశం జపమానస్తు సోమయాగ ఫలం లభేత్ ఏకాధ్యాయంతు యో నిత్యం పఠతే భక్తి సంయుతః రుద్రలోకమవాప్నోతి గణో భూత్వా వసే చిరం అధ్యాయం శ్లోకపాదం వా నిత్యం యః పఠతే నరః సయాతి నరతాం యావత్ మన్వంతరం వసుంధరే గీతాయా శ్లోకదశకం సప్త పంచచతుష్టయం ద్వౌ త్రీనేకం తదర్థం వా శ్లోకానాం యః పఠేన్నరః చంద్రలోకమవాప్నోతి వర్షాణామయుతం ధ్రువం గీతా పాఠ సమాయుక్తః మృదో మానుషతాం వ్రజేత్ గీతాభ్యాసం పునః కృత్వా లభతే ముక్తిముత్తమం గీతేత్యుచ్చార సంయుక్తః మ్రియమాణో గతిం లభేత్ గీతార్థశ్రవణాసక్తః మహాపాపయుతోపి వా వైకుంఠం సమవాప్నోతి విష్ణునా సహ మోదతే గీతార్థం ధ్యాయతే నిత్యం కృత్వా కర్మాణి భూరిశః జీవన్ముక్తః స విజ్ఞేయః దేహాంతే పరమం పదం మల నిర్మోచనం పుంసాం జలస్నానం దినే దినే సకృద్గీతాంభసి స్నానం సంసారమలనాశనం గీతామాశ్రిత్య బహవః బుభుజో జనకాదయః నిర్ధూతకల్మషాలోకే గీతాయాతాః పరం పదం ते शृण्वन्ति पठन्त्येव गीताशास्त्रमहर्निशम् न ते वै मानुषा ज्ञेया देवा एव न संशयः ज्ञानाज्ञानकृतं नित्यम् इन्द्रियैर्जनितं च यत् तत्सर्वं नाशमायाति गीतापाठेन तत्क्षणम् धिक्तस्य ज्ञानमाचारं व्रतं चेष्टां तपोयशः गीतार्थपठनं नास्ति नाधमस्तत्परो जनः संसारसागरं घोरं तत्तुमिच्छति यो जनः गीता नावं समारुह्य पारं याति सुखेन सह गीतायाः पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य श्रम एव ह्युदाहृतः एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः स तत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत् इति श्रीवराहपुराणे श्रीगीतामाहात्म्यं सम्पूर्णम् ఓం శాంతి శాంతి శాంతి. చెప్పేసండి సీత గారు లాస్ట్ జ్ఞానానందమయం చెప్పండి. జ్ఞానానందమయం దేవం నిర్మల స్ఫటికాకృతిం ఆధారం సర్వ విద్యానాం హయగ్రీవముపాస్మహే సర్వే సుఖినః సంతు సర్వే సంతు నిరామయాః సర్వే భద్రాణి పశ్యంతు మా కశ్చిత్ దుఃఖమాప్నుయాత్. ఓం శాంతి శాంతి శాంతి. జై. ఇంతటితో పారాయణం సంపూర్ణం. అందరికీ ధన్యవాదాలండి. థ్యాంక్ యూ సో మచ్.